अथ द्वितीयः सर्गः। स सागरमनाधृष्यमतिक्रम्य महाबल त्रिकूटस्य तटे लङ्कां स्थितः स्वस्थो ददर्शः। ततः पादपमुक्तेन पुष्पवर्षेण वीर्यवान् अभिवृष्टस्ततस्तत्र वपो पुष्पमयो हरिः। योजनानां शतं श्रीमान् स्थित्वाप्युत्तम विक्रमः अनिश्वसन् कपिस्तत्र न ग्लानिमधिगच्छति शतान्यहं योजनानां क्रमेयं सुबहुन्यवे किं पुनः सागरस्यां तं सङ्ख्यातं शतयोजनं स तु वीर्यवतां श्रेष्ठः प्लवतामपि चोत्तमः जगां वेगवान् लङ्कां लङ्घयित्वा महोदधिं साद्बलानि च नीलानि गन्धवन्ती वनानि च मधुमन्ती च मध्येन जगाम नगवन्ती च शैलांशतरुसञ्छन्नान् वनराजीश्च पुष्पिता अभिचक्राम तेजस्वी हनुमान् प्लवगर्षव स तस्मिन्नतले तिष्ठन् वनान्युपवनानि च स नगाग्रे स्थितां लङ्कां ददर्श पवनात्मजः सरलान् कर्णिकारांश्च खर्जूरांश्च सुपुष्पितान् प्रियालान् मुचुलिन्दांश्च कुटिजान् कीतकान् अपि प्रियङ्गुणगन्धपूर्णांश्च नीपान् सप्तच्छदांश्च तथा असनान् कोविदारांश्च करवीरांश्च पुष्पितान् पुष्पभारनिबद्धांश्च तथा मुकुलितान् अपि पादपान् वेगाकिरणान् पवनाधूतमस्तकान् हंसकारण्डवाकिरणा वापि पद्मोत्पलावृता आक्रीडान् विविधान् रम्यान् विविधांश्च जलाशयान् सन्ततान् विविधैर्वृक्षैः सर्वर्तुफलपुष्पितैः उद्यानानि च रम्यानि ददर्श कपिकुञ्जरा समासाद्य च लक्ष्मीवान् लङ्कां रावणपालितां परिखाभिः सपद्माभिः सोत्पलाभिरलङ्कृतां सीतापहरणात् तेन रावणेन सुरक्षितां समन्ताद् विचरद्भिश्च राक्षसैरुग्रधन्वभिः काञ्चनेनावृतां रम्यां प्राकारेण महापुरीं गृहेश्च गिरिशङ्कासैः शारदाम्बुदसन्निभैः पाण्डुराभिः प्रतोलिभिरुच्चाभिरभिसंवृताम् अट्टालकशताकीर्णां पताकाध्वजशोभितां तोरणैः काञ्चनैर्दिव्यैर्तथा पङ्क्तिविराजितैः ददर्श हनुमान् लङ्कां देवो देवपुरीमिव गिरिमूर्धने स्थितां लङ्कां पाण्डुरैर्भवनैः शुभैः ददर्श स कपिश्रेमान् पुरीमाकाशगामिव पालितां राक्षसेन्द्रेण निर्मितां विश्वकर्मणा प्लवमानामिवाकाशे ददर्श हनुमान् कपि बप्रप्राकाळजघनां विपुलाम्बुवनाम्बरां शतग्निशूलकेशान्तामट्टालकावतंसकां मनसेव कृतां लङ्कां निर्मितां विश्वकर्मणा द्वारमुत्तरमासाद्य चिन्तयामास वानरः कैलासनिलयप्रख्यमालिखन्तमिवाम्बरं ध्रियमानमिवाकाशमुच्छ्रितिर्भवनोत्तमैः सम्पूर्णा राक्षसैर्घोरेणागैर्भोगवतीमिव चिन्त्यां सुकृतां स्पष्टां कुबेराधुषितां पुरा दंश्राभिर्बहुभिः शूरैः शूलपट्टिसुपानिवे रक्षितां राक्षसैर्घोरैर्गुहामासि विषैरिव तस्या च महतीं गुप्तिं सागरं च निरीक्ष्य स रावणं च रिपुं घोरं चिन्तयामास वानरः आगत्यापीह हरयो भविष्यन्ति निरर्थका न हि युद्धेन वै लङ्का शक्या जेतुं सुरैरपि इमां त्वविस्मां लङ्कां दुर्गां रावणपालितां प्राप्यापि सुमहाबाहु किं करिष्यति राघवः अवकाशो न साम्नस्तु राक्षसेष्वभिगम्यते न दानस्य न भेदस्य नैव युद्धस्य दृश्यते चतुर्णामेव हि गतिर्वानराणां तरस्विनां बालिपुत्रस्य नीलस्य मम राज्ञस्य धीमतः यावज्जानामि वैदेहीं यदि जीवति वा न वा तत्रैव चिन्तयिष्यामि दृष्ट्वा तां जनकात्मजां ततः स चिन्तयामास मुहूर्तं कपिकुञ्जरः गिरेः शृङ्गे स्थितस्तस्मिन् रामस्याभ्युदयं ततः अनेन रूपेण मया न शक्या रक्षसां पुरी प्रवेष्टुं राक्षसैर्गुप्ता क्रूरैर्बलसमन्विते महोजसो महावीर्या बलवन्तश्च राक्षसा वञ्चनीया मया सर्वे जानकीं परिमार्गता लक्ष्यालक्ष्येन रूपेण रात्रौ लङ्कापुरी मया प्राप्तकालं प्रवेष्टुं मे कृत्यं साधयितुं महत्तां पुरीं तादृशीं दृष्ट्वा दुराधर्षां सुरासुरैः हनुमांश्चिन्तयामास विनिश्वस्य मुहुर्मुहुः केनोपायेन पश्येयं मैथिलीं जनकात्मजाम् अदृष्टो राक्षसेन्द्रेण रावणेन दुरात्मना न विनश्येत् कथं कार्यं रामस्य विदितात्मना एकामेकस्तु पश्येयं रहिते जनकात्मजां भूताश्चार्था विनश्यन्ति देशकालविरोधिता विक्लवं दूतमासाद्य तमः सूर्योदये यथा अर्थानर्थान्तरे बुद्धिर्निश्चितापि न शोभते घातयन्ति यः कार्याणि दूताः पण्डितमानिनः न विनश्येत् कथं कार्यं वैक्लव्यं न कथं भवेत् लङ्घनं च समुद्रस्य कथं नु न भवेत् वृथा मयि दृष्टे तु रक्षोभिः रामस्य विदितात्मना भवेत् व्यर्थमिदं कार्यं रावणानर्थमिच्छत न हि शक्यं क्वचित् सातुमविज्ञातेन राक्षसे अपि राक्षसरूपेण किमुतान्येन केनचित् वायुरप्यत्र नाज्ञातश्चरेदिति मतिर्मम न यत्रावेदितं किञ्चित् रक्षसां भीमकर्मणाम् इहाहं यदि तिष्ठामि स्वेन रूपेण संवृतः विनाशमुपयास्यामि भर्तुरर्थस्य हास्यति तदहं स्वेन रूपेण रजन्यां हर्षतां गतः लङ्कामभिपतिष्यामि राघवस्यार्थसिद्धये रावणस्य पुरीं रात्रौ प्रविश्य सुदुरासदां प्रविश्य भवनं सर्वं द्रक्ष्यामि जनकात्मजाम् इति निश्चित्य हनुमान् सूर्यस्य
तस्यास्तमयं कपिः आचकांक्षे तदा वीरो वैदेह्या दर्शनोत्सुकः सूर्ये चास्तं गते रात्रो देहं संक्षिप्य मारुतिः वृषदंशक मात्रोत बभूवाद्भुत दर्शनः प्रदोष काले हनुमान स्तूर्णमुत्पत्य वीर्यवान् प्रविवेश पुरीं रम्यां प्रविभक्त महापथां प्रासादमाला विततां स्तंभै कांचन सन्निभै सातकुम्भनिवेड्जालैर्गन्धर्वनगरोपमां सप्तभौमाष्टभौमैश्च सददर्श महापुरीं तलैः स्फटिक संकीर्णैः कार्तस्वर विभूषिते वैदुर्यमणिचित्रैश्च मुक्ताजाल विभूषिते तैस्तैः सुसुभिरेतानि भवनान्यत्र रक्षसां काञ्चनानि विचित्राणि तोरणानि च रक्षसां लङ्कामुद्योतयामाशु सर्वतः समलङ्कृताम् अचिन्त्यामद्भुताकारां दृष्ट्वा लङ्कां महाकविः आसीद् विषण्णो हृष्टश्च वैदेह्या दर्शनोत्सुकः स पाण्डुराविद्धविमानमालिनीं महार्ह जाम्बोनतजालतोरणां यशस्विनीं रावणबाहुपालितां क्षपाचरिर्भीमबलैः सुपालितां चन्द्रोऽपि साचिव्यमिवास्य कुरवंस्तारा गणैर्मध्यगतो विराजन् ज्योत्स्नावितानेन वितत्य लोकानुत्तिष्ठतेनेकसहस्ररश्मिः शङ्खप्रभं क्षीरमृणालवर्णामुद्गच्छमानं व्यवभासमानं ददर्श चन्द्रं स कपिप्रवीरः पप्लूयमानं सरसीवहंसम् इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे द्वितीयं श्री सीतारामचन्द्रार्पणम् अस्तु। तत्तृतीयः सर्गः सलम्बशिखरे लम्बे लम्बतोदय सन्निवेशत्वमास्थाय मेधावी हनुमान् मारुतात्मजः निशिलङ्कां महासत्त्वो विवेश कपिकुञ्जरः रम्य कानन्तोयाढ्यं पुरीं रावणपालितां शारदाम्बुधरप्रख्यैर्भवनैरुपशोभितां सागरोपं निर्घोषां सागरानिलसेवितां सुपुष्टबलसम्पुष्टां यथैव विटपावतीं चारुतोरन्निर्युभां पाण्डुरद्वारतोरणां भुजगाचरितां गुप्तां शुभां भोगवतीमिवातां सविद्युद्घनाकिरणां ज्योतिर्गणनिसेवितां चण्डमारुतनिर्ह्रादां यथा चाप्यमरावतीं सात्कुम्भेन माता प्राकारेणाभिसंवृतान् संवृतां किङ्किणीजालघोषाभिः पताकाभिरलङ्कृताम् आसाद्य सहसा हृष्टा प्राकारमविपेदीपान् विस्मयाविष्टहृदयः पुरीमालोक्य सर्वतः जाम्बूनदमयैर्द्वारैर्वैदुर्जकृतवेदिकैः भद्रस्फटिकमुक्ताभिर्मणिकुट्टिमभूषितैः तप्तहाटकनिर्यूहैः राजतामलपाण्डुरैः वैदुर्जकृतसोपानैः स्फाटिकान्तर्पांशुभिः चारुसञ्जवनोपेतैः खमिवोत्पतितैः शुभैः कौञ्चवर्हिणसङ्घुष्टैः राजहंसनिसेवितैः तुर्जाभरणनिर्घोषैः सर्वतः परिनादितां वस्वोक्सारप्रतिमां समीक्ष्य नगरीं ततः खमिवोत्पतितां लङ्कां जहर्ष हनुमान् कपिः तां समीक्ष्य पुरीं लङ्कां राक्षसाधिपते शुभाम् अनुत्तमां रिद्धिमतीं चिन्तयामास वीर्यवान् नेयमन्येन नगरी सख्याधर्षयितुं बलात् रक्षिता रावणबलैरुद्यतायुधपाणिवे कुमुदाङ्गदयोर्वापि सुसेनस्य महाकपे प्रसिद्धेयं भवेत् भूमिर्मैन्दद्विविधयोरपि विवस्वतस्तनूजस्य हरिश्च कुस्पर्वणः ऋक्षस्य कपिमुख्यस्य मम चैव गतिर्भवेत् समीक्ष्य च महाबाहो राघवस्य पराक्रमं लक्ष्मणस्य च विक्रान्तमभवत् प्रीतिमान् कपि तां रत्नवष्णोपेतां गोष्ठागारावतंसिकां यन्त्रागारस्तनिमृधिं प्रमदामिव भूषितां तां नष्टतिमिरां दीपैर्भास्वरैश्च महाग्रहे नगरीं राक्षसेन्द्रस्य सददर्श महाकपि अथ सा हरिशार्दूलं प्रविशन्तं महाकपिं नगरी स्वेन रूपेण ददर्श पवनात्मजं सातं वरं दृष्ट्वा लङ्का रावणपालिता स्वयमेवोत्थिता तत्र विकृताननदर्शना पुरस्तात् तस्य वीरस्य वायुसूनोरतिष्ठत मुञ्चमाना महानादमब्रवीत् पवनात्मजं कस्त्वं केन च कार्जेन इह प्राप्तो वनालय कथयस्वेह यत्तत्त्वं यावत् प्राणा धरन्ति ते न शक्यं खल्वियं लङ्का प्रवेष्टुं वानरत्वया रक्षिता रावणबलैरभिगुप्ता समन्ततः अथ तामब्रवीद्भिर्वीरो हनुमानग्रतः स्थितां कथयिष्यामि तत्तत्त्वं जन्मां त्वं परिपृच्छसे का त्वं विरूपणेन पुरद्वारेव तिष्ठसे किमर्थं चापि मां क्रोधान्निर्भत्स्यसि दारुणे हनुमद्वचनं श्रुत्वा लङ्का सा कामरूपिणी उवाच वचनं क्रुद्धा परुषं पवनात्मजम् अहं राक्षसराजस्य रावणस्य महात्मनः आज्ञाप्रतीक्षा दुर्धर्षा रक्षामि नगरीमिमाम् न शक्यं माम् अवज्ञाय प्रवेष्टुं नगरीमिमाम् अद्य प्राणैः परित्यक्तः स्वप्स्यसे निहतो मया अदहं हि नगरी लङ्का स्वयमेव प्लवङ्गमा सर्वतः परिरक्षामि अतस्ते कथितं मया लङ्काया वचनं श्रुत्वा हनुमान् मारुतात्मजः यत्नवान् स हरिश्रेष्ठः स्थितः शैलीवापरः स तां स्त्रीरूपविकृतां दृष्ट्वा वानरपुङ्गवः आबभाषेत मेधावी सत्त्ववान् प्लवगर्षवः द्रक्ष्यामि नगरीं लङ्कां साट्टप्राकारतोरणाम् इत्यर्थमिह सम्प्राप्तः परं कौतूहलं हि मे वनान्युपवनानिह लङ्कायाः काननानि च सर्वतो गृहमुख्यानि द्रष्टुमागमनं हि मे तस्य तद्वचनं श्रुत्वा लङ्का सा कामरूपिणी
भूय एव पुनर्वाक्यं बभासे परुषाक्षरं मामनिर्जित्य दुर्बुद्धे राक्षसेश्वर पालितां न शक्यं ह्यद्यते द्रष्टुं पुरीयं वानराधम ततः स हरिशार्दूलस्तामुवाच निशाचरीं दृष्ट्वा पुरीमिमां भद्रे पुनर्यास्ये यथा गतं ततः कृत्वा महानादं सा वै लङ्का भयङ्करं तलेन वानरश्रेष्ठं ताडयामास वेगिता ततः स हरिशार्दूलो लङ्कया ताडितो वृषं ननाद सुमहानादं वीर्यवान् मारुतात्मजः ततः संवर्तयामास वामहस्तस्य सोऽङ्गुलिः मुष्टिनाभिर्जघानैनं हनुमान् क्रोधमूर्छिता स्त्री चेति मन्यमानेन नाति क्रोधः स्वयं कृतः सा तु तेन प्रहारेण विह्वलाङ्गी निशाचरी पपात सा भूमो विकृताननदर्शना ततस्तु हनुमान् वीरस्तां दृष्ट्वा व्यनिपातितां कृपां चकार तेजस्वी मन्यमानः स्त्रियं च तां तयो वै भीष्मुद्विग्ना लङ्का सा गद्गदाक्षरं गुवाचागर्वितं वाक्यं हनुमन्तं प्लवङ्गमं प्रसीदसु महाबाहो त्रायस्व हरिषत्तमः समये सौम्य तिष्ठन्ति सत्त्ववन्तो महाबला अहं तु नगरी लङ्का स्वयमेव प्लवङ्गमा निर्जिताहं त्वया वीर विक्रमेण महाबला इदं च तथ्यं शृणु मे ब्रुवन्त्या वै हरीश्वर स्वयं स्वयं भुवा दत्तं वरदानं यथा मम यदा त्वां वानरः कश्चित् विक्रमाद् वस्मानयेत् तदा त्वया हि विज्ञेयं रक्षसां भयमागतं स हि मे समयः सौम्य प्राप्तोऽद्य तव दर्शनात् स्वयं भो भेतः सत्यो न तस्यास्ति व्यतिक्रमः सीतानिमित्तं राज्ञस्तु रावणस्य दुरात्मनः रक्षसां चैव सर्वेषां विनाशः समुपागतः तत्प्रविश्य हरिश्रेष्ठः पुरीं रावणपालितां विधत्स्व सर्वकार्याणि यानि यानि हवांशसि प्रविश्य शापोपहतां हरीश्वर पुरीं शुभां राक्षस मुख्यपालितां यदृच्छया त्वं जनकात्मजां सतीं विमार्ग सर्वत्र गतो यथा शुकं। जय जय श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे तृतीया ओम श्री सीतारामचंद्रार्पणमस्तु। अथ चतुर्थः सर्गः स निर्जित्य पुरीं लङ्कां श्रेष्ठां तां कामरूपिणीं विक्रमेण महातेजा हनुमान् कपिशत्तमः द्वारेण महावीर्यः प्राकारमवकुप्लुबे निशिलङ्कां महासत्त्वो विवेश कपिकुञ्जरः प्रविश्य नगरीं लङ्कां कपिराजहितङ्करः चक्रेत पादं सव्यं च शत्रूणां स तु मूर्धनि प्रविष्टा सत्त्वसम्पन्नो निशायां मारुतात्मजः स महापथमास्ताय मुक्तपुष्पविराजितं ततस्तु तां पुरीं लङ्कां रम्यामभिययो कपिः हसितोत्कृष्टनिर्दयैस्तीर्थूर्जघोषपुरस्कृते वज्राङ्कुशनिकासैश्च वज्रजाल विभूषिते गृहमेघे पुरी रम्या बभासे द्यौरिवाम्बुधे प्रज्ज्वाल तदालङ्कार रक्षो गणगृहे शुभे सीताभ्रसदृशैश्चित्रे पद्मस्वस्तिक संस्थिते वर्धमान गृहेश्चापि सर्वथा सुविभूषिते तां चित्रमाल्याभरणां कपिराजहितङ्करः राघवार्थे चरन् श्रीमान् ददर्श च ननन्द च भवनात् भवनं गच्छन् ददर्श कपिकुञ्जरा विविधाकृतिरूपाणि भवनानि ततस्ततः शुश्रावरुचिरं गीतं त्रिस्थानस्वरभूषितं स्त्रीणां मदनविद्धानां दिवि चाप्सरसामिव शुश्रावकाञ्ची निर्णदं नूपुराणां च निष्वनम् सोपाननिनदांश्चापि भवनेषु महात्मनाम् आस्फोटितनिनादांश्च स्फेटितांश्च ततस्ततः शुश्रावजप्तां तत्र मन्त्रान् रक्षो गृहेषु वै स्वाध्यायनिरतांश्चैव यातु दानान् ददर्श स रावणस्तव संयुक्तान् गर्जतो राक्षसानपि राजमार्गं समावृत्य स्थितं रक्षो गणं महत् ददर्श मध्यमे गुल्मे राक्षसस्य चरान् बहून् दीक्षितान् जटिलान् मुण्डान् गोजीनां वरवाससः दर्भमुष्टिप्रहरणानग्निकुण्डायुधांस्तथा कूटमुद्गरपाणिंश्च दण्डायुधधरानपि एकाक्षीणेकवर्णांश्च पयोदरपयो लम्बोदरपयोधरान् करालान् भुग्नवक्त्रांश्च विकटान् वामनांस्तथा धन्विना खड्गिनश्चैव शतग्निमुसलायुधान् परिघोत्तम हस्तांश्च विचित्रकवचोज्ज्वलान् नातिस्थूलान् नातिकृशान् नातिदीर्घातिहर्ष्वकान् नातिगूढान् नातिकृष्णान् नातिकुब्जान् न वामनान् विरूपान् बहुरूपान् स सुरूपान् स सुवर्चसा ध्वजिनः पताकिनश्चैव ददर्श विविधायुधान् शक्तिवृक्षायुधांश्चैव पट्टिशासनिधारिणः क्षेपनीपाशहस्तांश्च ददर्श स महाकपिस्रग्विनोस्त्वनुलिप्तांश्च वराभरणभूषितान् नानावेशसमायुक्तान् यथा स्वैरचरान् बहून् तीक्ष्णशूलधरांश्चैव वज्रिणश्च महाबलान् शतसाहस्रमभ्यग्रमारक्षं मध्यमं कपि रक्षोऽधिपतिनिर्दिष्टं ददर्शान्तः पुराग्रतः स तदा तद्गृहं दृष्ट्वा महाहाटकतोरणं राक्षसेन्द्रस्य विख्यातः मध्ये मूर्ध्नि प्रतिष्ठितं पुण्डरीकावतंसाभिः परिखाभिः समावृतं प्राकारावृतमत्यन्तं ददर्श स महाकपिः त्रिविष्टपनिभं दिव्यं दिव्यनादविनादितं बाजिहेषितसङ्घुष्टं नादितं भूषणैस्तथा रथैर्यानैर्विमानैश्च तथा हयगजैः शुभैः वारणैश्च चतुर्दन्तैः श्वेताभरणिचियोपमैः भूषितैर्
रुचिरद्वारं मत्तैश्च मृगपक्षिभिः रक्षितं सुमहावीर्यैर्यातुधानैः सहस्रशः रक्षसाधिपतिर्गुप्तमाविवेश गृहं कपिः स हेमजाम्बूनदचक्रवालं महार्हमुक्तामणिभूषितान्तं पराज्ञकाला गुरुचन्दनार्हं सरावनन्तःपुरमाविवेश। इत्यार्थे श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे चतुर्थ। ओम श्री सीतारामचंद्रार्पणम् अस्तु। जदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद पुरुषोत्तम।